प्रिय भक्तों, आज हम आपको कालों के काल महाकाल भगवान भोलेनाथ का एक ऐसा चमत्कारी मंत्र बताने जा रहे हैं जिसके मात्र 108 बार जाप या श्रवण से आपके मन में जो भी पाने की इच्छा है वो पूर्ण हो जाएगी। भगवान शिव के इस मंत्र के जाप या श्रवण से आपके जीवन से पैसों की समस्या पल भर में दूर हो जाएंगी। भोलेनाथ हर परेशानियों को दूर करते हैं और हर बिगड़े कार्य सफल बना देते हैं। आज हम आपको जो मंत्र बताने जा रहे हैं उसका जाप या श्रवण से भगवान भोलेनाथ की कृपा आप पर सदैव बनी रहेगी। आपके जीवन में कभी भी धन की समस्या नहीं होगी। इस मंत्र के जाप या श्रवण से आपके घर में सदैव सुख समृद्धि बनी रहेगी। तो आइए हम इस मंत्र का जाप कर लेते हैं। बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फ़ोन पर चला देनी है और ध्यान रहे कि इस मंत्र का श्रवण पूरा 108 बार करनी है। अगर इससे भी ज़्यादा कर सके तो दोबारा से वीडियो को चला दें। वीडियो पसंद आए तो दिल से एक लाइक ज़रूर करें और हमारे चैनल को सब्सक्राइब अवश्य करें। कमेंट में हर हर महादेव लिखना ना भूलें। मंत्र इस प्रकार है। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा। वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा। वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव। कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा। वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां। धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा। वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव, कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपया मां धनवान् भूत्वा वरदानं प्रदीयतां। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्। मम जीवनस्य दुःखानि विमुक्तानि सन्तु। हे महादेव कृपाय मां धनवान् भूत्वा वरदानं प्रदीयताम्।